Okay, so now let's come to our kru dhatu in all the four lakaras. Okay, कृ धातोः वर्तमाने लट् करोति कुरुतः कुर्वन्ति करोषि कुरुतः कुरुथ करोमि कुर्वः कुर्मः कृ धातोः भविष्यति लृट् फ्यूचर टेंस करिष्यति करिष्यतः करिष्यन्ति करिष्यसि करिष्यतः करिष्यथ करिष्यामि करिष्यावः करिष्यामः कृ धातोः अनद्यतनभूते लङ् अकरोत् अकुरुताम् अकुर्वन् अकरोः अकुरुतम् अकुरुत अकरवम् अकुर्व अकुर्मा कृ धातोः आज्ञायां प्रार्थनायां च लोट् लकारः ऑर्डर रिक्वेस्ट करोतु कुरुतात् कुरुतां कुर्वन्तु कुरु कुरुतात् कुरुतं कुरुता करवाणि करवाव करवाम